एवं गुणविशेषणविशिष्टायाम् अस्यां शुभतिथौ श्रीभगवदाज्ञाय भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थं श्रीभोगश्रीनिवासमेत श्रीपद्मावती दिव्यश्री चरणारविन्दयो राजराष्ट्र अभिवृद्ध्यर्थं, लोकक्षेमाभिवृद्ध्यर्थं, सर्वेषां महाजनानां क्षेमश्रैरवीरविजाैरारोग्य अष्ट ऐश्वर्याभिवृद्ध्यर्थं, धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थम्, इष्टकाम्यार्थसिद्ध्यर्थं, मनोवाञ्छितफलपूर्णफलसिद्ध्यर्थं, राजद्वारि सर्वकार्यानुकूलसिद्ध्यर्थं, श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं, श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः प्रातःकाल कल्याणोत्सवाङ्ग आचार्यमुखेन कारयिष्ये। అదే 2.5 రూపాయలు నలుగురు వచ్చేసి ఇంటికి. ஸ்ரீ வெங்கடேஸ்வரா பக்தி சேனல் திருச்சுகனூரிலிருந்து நேரலையாக ஒளிபரப்பும் ஸ்ரீ போகஸ்ரீனிவாசர் சமேத ஸ்ரீ அலர்மேல் மங்கை தாயாரின் திரு கல்யாண உற்சவத்தை சின்னத்திரையில் மூலமாக பக்தி ஸ்ரத்தையுடன் கண்டு வணங்க வந்திருக்கும் பக்த சிறுவன்மணிகளை அன்புடன் வரவேற்கின்றது. பாசிதூர்த்து கிடந்த பார்மகளுக்கு பண்டொரு நாள் மாசுடம்பில் நீர்வாரா மானமிலா பன்றியாம் தேசுடைய தேவர் திருவரங்கச் செல்வனார் பேசி இருப்பனகள் பேர்க்கவும் பேராவே. கல்பத்திலே ஹிரண்யாட்சன் என்னும் அசுரன் பூமி பிராட்டியை கவர்ந்து கடலுள் புகுந்து ஒளித்து வைத்துக் கொண்டான். அரக்கனை வீழ்த்த ஸ்ரீமன் நாராயணன் ஸ்ரீ வராக அவதாரம் எடுத்து கடலுக்கடியில் அமிழ்ந்து கிடந்த பூமி பிராட்டியை மீட்டுக் கொணர்ந்தான். இவள் சேர்த்தியாலே எம்பெருமானுக்கு உள்ள பெருமை பொறுமையின் சிகரம் பூமி பிராட்டி என்று ஆயிற்று. இவளை கடலினின்று மீட்டு சர்வலோகேஸ்வரியாக பட்டாபிஷேகம் செய்தான். கல்பத்திலே தான் பட்ட துன்பத்தை தன் மடியில் தவழும் இப்பூமியின் கண் வாழும் சேத்தனர்களுக்கு, உயிரினங்களுக்கு துன்பம் நேரிடும் போது எவ்வாறு காப்பாற்றுவாய் என்று எம்பெருமானை கேட்க, அதை நிரூபிக்க சீதையாகவும் மேலே சேஷாச்சலபதியாகவும் ஸ்ரீனிவாச ஹிருதயவாசியான அலர்மேல் மங்கை தாயாராகவும் அவதரித்து நம்மை ரட்சித்தாள். இதையெல்லாம் நாம் நேர்கொடு நேராக கண்டோம் இல்லை. எனவே எம்பெருமான் திருவுள்ளக் கருத்தாலே ஆண்டாளாக பெரியாழ்வார் திருமகளாக கிடைக்கப் பெற்று அமுதமொழிகளாக தேனினும் இனிய தீன் தமிழிலே வேத விழுப்பொருள்களை பாசுரங்களாக இயற்றி எல்லோராலும் வாசித்தும் கேட்டும் இன்புறும் வண்ணமாகவும் நமக்கு அனுகிரகித்தாள். இதை இன்றளவும் மார்கழி 30 நாட்களும் நாம் செவிமடுத்து பலன்களையும் பெறுகிறோம். இதோ தாயார் திருமங்கல்யச் சரடுகளை தனக்கு வஸ்திரமாக அணிந்து கொண்டு ஜெகஜோதியாக காட்சி அளிக்கிறாள். மேலே அர்ச்சக சுவாமியும் இவ்விடத்திலே பூஜை புனஸ்காரங்கள் செய்து சுத்தியையும் மேலே விஸ்வக்சேனர் பூஜையும் துவங்க இருக்கிறார். ஆண்டாளின் ஈரச்சொற்கள் நம்மை காக்கும் ரட்சையாக இருக்கிறது. இப்படிப்பட்ட ஆண்டாளை பிரபத்தியே என்று சரண் அடைந்த சுவாமி தேசிகன் ஸ்ரீ பூஸ்துதி என்னும் அற்புத ஸ்தோத்திரங்களை பூமி பிராட்டியின் மீது, இவளின் தயை மீது, பொறுமையின் மீது நாவினிக்க ஸ்தோத்திரங்களை ஏற்றருளினார். இப்பூமி தேவியின் பெருமைகளை சற்று பார்ப்போம். நாம் நினைத்த வேண்டும் பலன்களை அளிப்பவள் பொறுமையின் எல்லை நிலம் என்று அழைக்கப்படும் இந்த பூமி பிராட்டி. இவளிடத்திலே உள்ள குணப்பூர்த்தி இந்த ஏழுமலையை தனதாக்கிக் கொண்ட வராக பெருமானின் தேவி பக்தர்களிடத்திலே எந்தவித எதிர்பார்ப்பும் இல்லாது பலனை மட்டுமே அருள்பவள். துவாம் வியாஹிருதிஹி பிரதமதः பிரணவः பிரியம் தே சம்வேதயத்யகில மந்திரகணகத்தமேவ இத்தம் பிரதீத விபவாம் இதரேஷு இதானீம் ஸ்தோத்தும் யதரவதவனேஹதி. தேவசவிதः. पवित्रेण सवेन च इदं ब्रह्म पुणीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयज्ञस्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु। पादप्राणेन शिरोमयो भोः। या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनेताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानेरध्येति ऋषिभिः सम्भृतगं रसम् सर्वगं सपूतमश्याते स्वदितं मातरिश्वना पावमानेर्यो अध्येते ऋषिभिः सम्भृतगं रसम् तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकम् पावमाने स्वस्त्ययनेः सुदुघा हि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुघा हि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् शतोद्यामकं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुणेमहे इन्द्रः सुनीति सह मा पुनातु। सोम स्वस्त्या वरुण समेत्य। यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। ॐ अश्मन्नोर्जं पर्वतेषु श्रियाणामध्य ओषधेभ्यो वनस्पतिभ्यो अधिसम्भृतं पयाः तार्णयिषमोर्जं धत्तमरुतः सग्निर्राणा अश्मग्रस्ते क्षुण्मये तवोर्ग्यं विष्मस्तन्ते सुगृच्छतु इमामे अग्न इष्टगाधेन वसन्त्वे का चदश चदश च शतं च सहस्रं चायुतं चायुतं च नियुतं च नियुतं च अर्बोदं च न्यर्बोदं च समुद्रश्च मध्यं चान्तश्च परार्धश्च एतामे अग्न इष्टगाधेन वसन्त्वमुत्र मुष्मिं लोके ऋतवस्थरतावृधा ऋतुष्ठास्थारतावृधाः घृतश्च्युतो मधुश्च्युतो विराजो नाम कामदुगा अक्षीयमाणाः समुद्रस्य त्वावकयाग्नपर्ययामसे पावको अस्मभ्यग्न शिवो भव हिमस्य त्वा जरायुणाग्नपर्ययामसे पावको अस्मभ्यग्न शिवो भव उपज्मन्नोपवेतसेवतरणदेष्वा अग्ने पित्तमपामासि मण्डो किताभिरागये सेमन्नो यज्ञं भगवर्णग् शिवं कृधे अपामिदन्ययनग् समुद्रस्य निवेशनम् अन्याग्नस्ते अस्मत्तापन्दुहेतयः पावको अस्मभ्यग्न शिवो भव अग्नेः पावकरोचिषा मन्द्रया देवजिह्वया। आदेवान् वक्षि यक्षि च स नः पावगदे दिवोऽग्ने देवां इहावह उपायज्ञहविश्च नः पावकयायश्चितयन्त्या कृपाक्षामन्रुच उषसो न भानुना तोर्वन्नयामन्यतशस्य नोरण आयो घृणेन तदृशो अजराः। नमस्ते हरसे शोचिषे नमस्ते अस्त्वर्चिषे अन्याग्नस्ते अस्मत्तापन्दहेतयः पावको अस्मभ्यग्न शिवो भव। नृषदेवेळप्सुषदेवेड्बर्हिषदेवेड् पानसदेवेड् स्वर्विदेवेड् ये देवा देवानां यज्ञिया यज्ञियानाग संवत्सरेणमुपभागमासते। आहुतादो हविषो यज्ञ अस्मिन् स्वयं पिबन्तु मधुनो घृतस्य। ये देवा देवेष्वधिदेवत्वमायन्य ब्रह्माणः पुर एतारो अस्य। येभ्यो नृते पवते धाम किञ्चन न ते दिवो न पृथिव्या अधिष्णुष। प्राणदा अपानदा व्यानदा वर्चोदा परिबोधाः। अन्याग्नस्ते अस्मत्ताबन्धुहृदयः पावको अस्मभ्यग् शिवो भव। अग्नस्तिग्मेन शोचिषाया सद्विश्वन्यत्रिणम् अग्निर्नो वणुते रयम् य इमा विश्वा भुवनानि जह्वदिषर्होतान्यसेदत् पितानः। स आशिषा द्रवेणमिच्छवानः प्रथमच्छदवराौ आविवेश। यज्ञस्वेदासेदधिष्ठानमारम्भाणं कथम स्वेत्कथासेत्। यतो भूमिं जनयन् विश्वकर्मा विद्यामौर्णोन्महिना विश्वचक्षाः। विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात्। सम्बाहुभ्यां धमति सम्पतत्रेर्द्याव भूमे जनयन् एव एकः। यज्ञस्वेद्वनङ्ग उष वृक्ष आशयतो या पृथिवी निष्टतक्षुः। मनीषिणो मनसा पृच्छते दुदद्यदद्यतिष्ठत् भुवनानि धारयन्। या ते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्नुते मा। शिक्षा सख्यभ्यो हविषस्वधाव स्वयं यजस्व तन्वं रधानः। वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम। स नो विश्वानि हवनानि जोषत् विश्वशम्भुरवसे साधुकर्मा। विश्वकर्मन् हविषा वावृधानः स्वयं यजस्व पृथिवे मुतद्याम्। मुह्यं त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु। विश्वकर्मन् हविषा वर्धनेन त्रातारमिन्द्रमकृणोरयुध्यम्। तस्मै विषः समानमन्दपूर्वेरयमुग्रो विहव्यो यथा सत्। चक्षुषः पिता मनसा हि धीरो घृतमेन अजनन्नं नमने यदेदन्ता अददृहन्त पूर्व आदित्या वा पृथिवी अप्रथिताम् विश्वकर्मा विमाना आद्विहाय धाता विधाता परमोत संवृक् तेषामिष्टानि समिषा मदन्ति यत्रा सप्तर्षेन् पर एकमाहुः यो नः पिता जनिता यो विधाता धामानि वेदभुवनानि विश्वा यो देवानां नामधा एक एव तज्ञसम्प्रष्टं भुवनायन्त्यन्या त आयजन्तद्रवेणज्ञ समस्मार्षयः पूर्वे जरितारुणभूणाम् असोर्ते सोर्ते रजसि निषत्ते ये भूतानि समकृण्वन्निमाने परो दिवा पर एना पृथिव्या परो देवेभिरसुरैर्यदस्ति काग्यस्वद्गर्भं प्रथमं दध्र आपो यत्र देवाः समपश्यन्त पूर्वे तमिद्गर्भं प्रथमं दध्र आपो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्येकमर्पेतं यस्मिन् विश्वानि भुवनानि तस्थुः न तं वेदाथय इमा जजानान्यद्विष्माकमन्तरं बभूव निहारेण प्रावृता जल्प्या चासुतृप उग्धशासश्चरन्ते विश्वकर्माह्यजनिष्ट देव आदिद्गन्धर्वो अभवत् द्वितीयः द्वितीयः पिता जनितौषधीनामपां गर्भं व्यादधात् पुरुत्र। आशुश्रिशानो वृषभो न भीमो घनाघनक्षोभणश्चर्ष मीनाम् सङ्क्रन्दनो निमिष एकवीरशतज्ञसेना अजयः सागमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्साहध्वयुधो नर इषो हस्तेन वृष्णा स इषो हस्ते सनेषङ्गभर्वाशे सज्ञस्रष्टा सयुध इन्द्रो गणेन सज्ञसृष्टजत्सोमपाबाहुषद्युग्रधन्वा प्रतिहिताभिरस्त बृहस्पते परिदीया रथेन रक्षोः मित्राम् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन् अस्माकमेध्यविता रथानाम् बलविज्ञायस्थवीरः प्रवीरः सहस्वान् वाजे सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित् गोत्रभिदं गोविदं वज्रबाहुञ्जयन्त मज्म प्रमृणन्दमोजसा इमज्ञ स जाता अनुवीरयध्वमिन्द्रज्ञ सखायो अनुसज्ञरभध्वम्। अभिगोत्राणि सहसा गाहमानोदयो वीर शतमन्युरिन्द्राः दुश्चवनः प्रतनाशालयुध्योऽस्माकज्ञ सेना अवतु प्रयुत्स इन्द्र आसाम् एता बृहस्पतिर्दक्षिणा यज्ञः पुरयेद सोमाः देवसेनानामभिभञ्जतेनान् जयन्तेनां मरुतो यन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानां मरुताग्निशर्ध उग्रम् महामानसां भुवनच्यवानां घोषो देवानां जयतामुदस्थात् उद्धर्षय मघवन्नायोधान्युत्सत्त्वानां मामकानां मनाज्ञसे उद्भ्रत्रहन् वाजिनां वाजिनान्युद्रथानां जयतां यन्तु घोषाः अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु ओ देवा अवगाहवेषु अमेषां चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्ये परेहि अभिप्रेहि निर्दाह हृत्स्वशोके रन्धेनामित्रास्तमासा सचन्ताम् अवसृष्टा परापदशरव्ये ब्रह्मसग्रषिते गच्छामित्रान् प्रपद्यस्व मामेषां कञ्च नोच्छेषः प्रेता नर इन्द्रो वः शर्म यच्छतो उग्रावः सन्तु बाहवो नाधृष्या यथा सथा असौ यासेनाः मरुतः परेषामभ्यैतेन ओजसा स्पर्धमाना ताङ्गोह ततमसा पव्रतेन यथा मे अन्यो अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमाराविशिखा एव तन्न इन्द्रो बृहस्पतिरदिति शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरेयो वरेवस्कृणोतु जयं तन्त्वानो देवा मदन्तु उदेनमुत्तरान्नयाग्ने घृतेनाहुता रायस्पोषेण सग्सृज प्रजया च बहुं कृधि इन्द्रेमं प्रातरान्नाय स जातनामसद्वसि समेनं वर्चसा सृज देवानां भागदा असत् यस्य कुर्मो गृहे हव्यस्तमग्नवर्धया त्वं तस्मै देवा अधिब्रवन्नयं च ब्रह्मणस्पतिः उदुत्वा विश्वे देवा अग्ने भरन्तु चित्तेभिः स नो भव शिवस्त्वज्ञ सुप्रतीको विभावसः पञ्चदिशो देवेर्यज्ञमवन्तु देवी रपामतिन्दुर्मतिं बाधमानाः रायस्पोषे यज्ञपतिमा भजन्। सन्ति रायस्पोषे अधियज्ञो अस्थात् समेध्ये अग्ना अधिमामहान उग्धपत्रकेभ्यो गृभीतः तप्तं घर्मं परिगृह्य यजन्तोर्जा यद्यज्ञमयजन्त देवाः देव्याय धर्त्रे जोष्ट्रे देवश्रीः श्रीमणाशतपयोः परिगृह्य देवा यज्ञमायन् देवा देवेभ्यो अध्वर्यन्तो अस्थुः वेदज्ञः विश्रमिता वेदज्ञ हविष्टमितज्ञ शमिता यजध्यै तुरीयो यज्ञो यत्र हव्यमेति ततो वाका आशिषो नो जुषन्त सूर्यरश्मिर्हरे केशः पुरस्तात् सविता ज्योतिरुदयाम् अजस्रम् तस्य पूषा प्रसवे याति विद्वान् सम्पश्यन् विश्वभुवनानि गोपाः विमान एष दिवो मध्य आस्त आपप्रिवान् रोदसी अन्तरिक्षम् स विश्वाचेरभिचष्टे घृताचेरन्तर पूर्वमपरं च केतुम् उक्षासमुद्रो अरुणस्वपर्णः पूर्वस्य योनिं पितुराविवेश मध्ये दिवो निहेतः पृश्निरश्मा विचक्रमे रजसस्पात्यन्तौ इन्द्रं विश्वा अविवृधन् समुद्रव्य च सङ्गिराः रथेतमग्नारथेनां वाजानाज्ञ सत्पतिं पतिम् देवहोर्यज्ञ आच वक्षत् स्वं नहोर्यज्ञ आच वक्षत् यक्षदग्निर्देवो देवा आच वक्षत् वाजस्य मा प्रसव उद्ग्राभेणोदग्रभीत् अधा सपत्नानिन्द्रो मे निग्राभेणाधराम् अकः उद्ग्राभं च निग्राभं च ब्रह्म देवा अविवृधन् अधा सपत्नानिन्द्राग्नि मे विशोचेनान् यस्य ताम् क्रमध्वमग्निनानाकमुख्यज्ञहस्तेषु बिभ्रतः दिवस्पृष्टज्ञस्वर्गत्वा मिश्रा देवेभिराध्वम् प्राचीमनुप्रदिशं प्रेहि विद्वानग्नेरग्ने पुरो अग्निर्भवेह विश्वा आशादीद्या नो विभाह्योर्जन्म धेहि द्विपदे चतुष्पदे पृथिव्या अहमुदन्तरिक्षमारोह मन्दरिक्षाद्दिवमारोहम् दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगमहम् स्वर्यन्तो नापेक्षन्त आद्याग् रोहन्ति रोदसी यज्ञं ये विश्वतो धारज्ञ सुविद्वाग् सोविते निरे अग्ने प्रेहि प्रथमो देवयतां चक्षुर् देवानामुतमर्त्यानाम् यक्षमाणा भृगोभिः सजोषा स्वर्यन्तो यजमाना स्वस्ति नक्तोषा सा समानसा विरोपेधापयेते शिशुमेकज्ञसमीचे द्यावाक्षमा रुक्म अन्तर्विभाति देवा। अग्निं धारयन् द्रविणोदाः अग्नेः सहस्राक्षशतमूर्धन् छदन्ते प्राणाः सहस्रं यानाः त्वग्निसाहस्रस्य राय एषिषे तस्मै ते विधेम वाजाय स्वाहा। सुपर्णासि गरुत्मान् पृष्ठे पृथिव्यास्येदा भासान्तरिक्षमाप्रणज्योतिष निवमुत्तभानतेजसा दिश उद्रुग्ह आजुह्वानः स्वप्रतीकः पुरस्तादग्ने स्वयोनिमासेदसाधुया अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत ताज्ञसवितुर्वरेण्यस्य चित्रामाहं वृणे स्वमतिं विश्वजन्याम् यामस्य कण्वो अदोहत्प्रपेनाज्ञ सहस्रधारां वयसा महेङ्गाम् विधेम ते परमे जन्मन्नग्ने विधेमस्त्वमैरवरे सधस्थे यस्माद्योनेरुदारेधाय जेतं व्रत्वे हवेग्निषे जुहुरे समिद्धे प्रेद्धो अग्ने दीदिः पुरो नोजस्रया सूर्म्याय वेष्ठा त्वाज्ञशश्वन्त उपायन्ति वाजाः अग्नेतमद्याश्वन्नस्तोमे क्रतुन्न भद्रग्हृदि स्पृशम् हृद्यामात ओहैः चित्तिञ्जुहामि मनसा घृतेन यथा देवा इहागमन् वेतिहोत्रार्तावृधा पत्ये विश्वस्य भूमानो जुहोमि विश्वकर्मणे विश्वाहादाभ्यग्ने हविः सप्तते अग्ने समिधः सप्त जिह्वाः सप्तर्षयः सप्त धाम प्रियाणि सप्तहोत्राः सप्त धात्वा यजन्ते सप्तयोनिरापृणस्व घृतेन स्वाहा। ॐ इच्छमानः तस्मै एतत् भागधेयमिति भागधेयं प्रेति अयच्छन् एतत् वै अग्नेः अग्निहोत्रमित्यग्निहोत्रम् एतरिः खलु वै एषः जातः यदिः सर्वः चितः जाताय एव अस्मै अन्नम् अपीति दधाति सः एनम् प्रीतः प्रीणाति वसीयान् भवति। ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् एषः गार्हपत्य इति गार्हपत्यः चीयते अथ क्व अस्य आहवनीय इत्याहवनीयः इति असौ आदित्यः इति ब्रूयात्। एतस्मिन् हि सर्वाभ्यः देवताभ्यः जुह्वति यः एवं विद्वान् अग्निं छिनुते साक्षादिति सा अक्षात् एव देवताः रुध्नोति। अग्ने यशस्विन् यशसा इमम् अर्पय इन्द्रावतीमितीन्द्रावतीम् अपचितीमित्यपचितीम् इह एति वः अयम् मूर्धा परमेष्ठी सुवर्चा इति सुवर्चा आह समानानाम् उत्तमश्लोक इत्युत्तम श्लोकः अस्तु। भद्रम् पश्यन्तः उपेति सेदुः अग्रे एतपः दीक्षाम् ऋषयः सुवर्विद इति सुवः विदः ततः क्षत्रम् बलम् ओजः च जातम् तत् अस्मै देवाः अभिसमिति नमन्तु धाता विधातेति विधाता परमा उत सन्दृगिति संदृक् प्रजापतिरिति प्रजापतिः परमेष्ठी विराजेति विराजा स्तोमा आह छन्दागंसि निविद इति निविदः मे आहुः। एतस्मै राष्ट्रम् अभिसमिति नमाम अभ्यावर्तध्वमित्यभि आवर्तध्वम् उपेति मा एति इता साकम् अयम् शास्ता अधिपतिरित्यधिपतिः वः अस्तु अस्या विज्ञानमिति विज्ञानम् अनुसमितिरभध्वम् इमम् पश्चात् अन्विति जीवाथ सर्वे राष्ट्रभृत इति राष्ट्रभृतः एताः उपेति दधाति एषा वै अग्नेः चितिः राष्ट्रभृतिति राष्ट्रभृत् तया एव अस्मिन् राष्ट्रं दधाति राष्ट्रम् एव भवति न अस्मात् राष्ट्रं भृगुंशते। यथा वै पुत्रः जातः म्रियते एवं वै एषः म्रियते। यस्य अग्निः उख्यः उद्वायतीत्युत् वायति यत् निर्मन्थ्यमिति निः मन्थ्यम् कुर्यात् भ्रातृव्यम् अस्मै जनयेत् सः एव पुनः परीध्य इति परीध्यः स्वात् एव एनं योनेः जनयति न अस्मै भ्रातृव्यं जनयति तमः वै एतं गृह्णाति। यस्य अग्निः उख्यः उद्वायतीत्युत् वायति मृत्युः तमः कृष्णं वासः कृष्णा धेनुः दक्षिणा तमसा एव तमः मृत्युम् अपेति हते हिरण्यं ददाति ज्योतिः वै हिरण्यं ज्योतिषा एव तमः अपेति हते अथो इति तेजः वै हिरण्यं तेजः एव आत्मन् धत्ते सुवः न घर्मः स्वाहा सुवः न शुक्रः स्वाहा सुवः न ज्योतिः स्वाहा सुवः न सूर्यः स्वाहा सुवः न सूर्यः स्वाहा अर्कः वै एषः यत् अग्निः असौ आदित्यः अश्वमेध इत्यश्वमेधः यत् एताः आहुतिरित्याहुतिः जुहोति अर्काश्वमेधयोरित्यर्क अश्वमेधयोः एव ज्योतिगंषि समिति दधाति एषः ह तु वै अर्काश्वमेधीत्यर्क अश्वमेधी यस्य एतत् अग्नौ क्रियते आपः वै इदम् अग्रे सलिलम् आसीत् सः एतां प्रजापतिरिति प्रजापतिः प्रथमां चितिम् अपश्यत् ताम् उपेति अधत्त तत् इयम् अभवत् तं विश्वकर्मेति विश्वकर्मा अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः एतां द्वितीयां चितिम् अपश्यत् ताम् उपेति अधत्त तत् अन्तरिक्षम् अभवत् सः यज्ञः प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणम् अब्रवीत् उपेति त्वा एति अयानि इति केन मा उपैष्यसीत्युप ऐष्यसि इति दिश्याभिः इति अब्रवीत् तं दिश्याभिः उपैदित्युप ऐत् ताः उपेति अधत्त ताः दिशः अभवन् सः परमेष्ठी प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणं च यज्ञं च अब्रवीत् उपेति वा अम् एति अयानि इति न इह लोकः अस्ति इति अब्रूता अं सः एतां तृतीयां चितिम् अपश्यत् ताम् उपेति अधत्त तत् असौ अभवत् सः आदित्यः प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणं च यज्ञं च अब्रवीत् उपेति वा अम् एति अयानि इति न इह लोकः अस्ति इति अब्रूता अं सः परमेष्ठिनम् अब्रवीत् उपेति त्वा एति अयानि इति केन मा उपैष्यसीत्युप ऐष्यसि इति लोकं प्रणयेति लोकं प्रणया इति अब्रवीत् तं लोकं प्रणयेति लोकं प्रणया उपैदित्युप ऐत् तस्मात् अयातयाम्नीत्ययातयाम्नि लोकं प्रणेति लोकं प्रणा अयातयामेत्ययातयाम आहि असौ आदित्यः। तान् ऋषयः अब्रुवन् उपेति वः एति अयामा इति केनानः उपैष्यथेत्युप ऐष्यथ इति भूम्ना इति अब्रुवन् तान् द्वाभ्याम् चितिभ्यामिति चितिभ्याम् उपायन्नित्युपायन् सः पञ्चचितीक इति पञ्चचितीकः समिति अपद्यत यः एवं विद्वान् अग्निं छिनुते भूयान् एव भवति अभीति इमान् लोकान् जयति विदुः एनं देवाः। अथो इति एतासाम् एव देवतानां सायुज्यं गच्छति। वयः वै यत् अग्निचिदित्यग्निचित् पक्षिणः अश्नीयात् तम् एव अग्निम् अद्यात् आर्तिम् एति ऋच्छेत् संवत्सरमिति संवत्सरं व्रतं चरेत् संवत्सरमिति संवत्सरं हि व्रतं न अतीति पशुः वै एषः यत् अग्निः हिनस्ति खलु वै तं पशुः यः एनम् पुरस्तात् प्रत्यञ्चम् उपचरतीत्युपचरति तस्मात् पश्चात् प्राङ् उपचर्य इत्युपचर्यः आत्मनः अहिगंसायै तेजः असि तेजः मे यच्छ पृथिवीं यच्छ। पृथिव्यै मा आपाहि ज्योतिः असि ज्योतिः मे यच्छ अन्तरिक्षं यच्छ अन्तरिक्षात् मा आपाहि सुवः असि सुवः मे यच्छ दिवं यच्छ दिवः मा आपाहि इति आह एताभिः वै इमे लोकाः विधृता इति विधृताः यत् एताः उपदधातीत्युपदधाति एषां लोकानां विधृत्या इति विधृत्यै स्वयमातृण्णा इति स्वयम् आतृण्णाः उपधायेत्युपाधाय हिरण्येष्टका इति हिरण्या इष्टकाः उपेति दधाति इमे वै लोकाः स्वयमातृण्णा इति स्वयम् आतृण्णाः ज्योतिः हिरण्यं यत् स्वयमातृण्णा इति स्वयम् आतृण्णाः उपधायेत्युपाधाय हिरण्येष्टका इति हिरण्या इष्टकाः उपदधातीत्युपदधाति इमान् एव एताभिः लोकान् ज्योतिष्मतः कुरुते अथो इति एताभिः एव अस्मै इमे लोकाः प्रेति भान्ति याः ते अग्ने सूर्ये रुचः उद्यत इत्युत यतः दिवम् आतन्वन्तीत्या आतन्वन्ति रश्मिभिरिति रश्मिभिः ताभिः सर्वाभिः रुचे जनाय नः कृधीयाः वः देवाः सूर्ये रुचः गोषु अश्वेषु याः रुचः इन्द्र अग्नि इतीन्द्र अग्नि ताभिः सर्वाभिः रुचं नः धत्ता बृहस्पते रुचं नः धेहि ब्राह्मणेषु रुचं राजस्विति राजासु नः कृधि रुचं विश्येषु शूद्रेषु मयि धेहि रुचा रुचं द्वेधा वै अग्निं चिक्यानस्य यशः इन्द्रियं गच्छति अग्निं वा आचितम् ईजानं वा यत् एताः आहुतिरित्याहुतिः जुहोति आत्मन् एव यशः इन्द्रियं धत्ते श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपमगस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने। गजमुखी सारसनयने सफलमनोरथ साधन शुभदे सरसिज मुखी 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 सारसनयने। हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी हरिवक्षस्थल स्थिरनिवासिनी सुरुचिरमङ्गल सुखस्वरूपिणी हरिवक्षस्थल स्थिरनिवासिनी सुरुचिरमङ्गल सुखस्वरूपिणी सरसिजमुखी सारसनयने सफलमनोरथ साधन शुभदे सरसिजमुखी सारसनयने। भवभयभञ्जनी भक्तजनावनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भवभयभञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भुवि परदेवते। जुहुयात् शान्तिः एव एषा अग्नेः गुप्तिः आत्मनः हविष्कृत इति हविः कृतः वै एषः यः अग्निं चिनुते यथा वै हविः स्कन्दति एवं वै एषः स्कन्दति यः अग्निं छित्त्वा स्त्रियम् उपैतीत्युपएति मैत्रावरुण्येति मैत्रावरुण्या आमिक्षया यजेत मैत्रावरुणतामिति मैत्रावरुणताम् एव उपेति एति आत्मनः अस्कन्दाय यः वै अग्निं ऋतुस्थामित्युर्तुस्था वेद ऋतुरुऋतुरित्युर्तुः ऋतुः अस्मै कल्पमानः एति प्रतीति एव तिष्ठति संवत्सर इति संवत्सरः वै एषः यत् अग्निः ऋतुस्था इत्युर्तुस्थाः तस्य वसन्तः शिरः ग्रीष्मः दक्षिणः पक्षः वर्षाः पुच्छम् शरत् उत्तर इत्युत्तरः पक्षः। ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि। तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। వచ్చెను అలమేలు మంగ, వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ, వచ్చెను అలమేలు మంగ. బంగారు చేది విడీలు పూని, బంగారు చేది విడీలు పూని, శృంగారవతులు వేవేలో రాగా. బంగారు చేది విడీలు పూని, శృంగారవతులు వేవేలో రాగా. రంగైన విల్జామరలు వీవ, రంగైన విల్జామరలు వీవ, మాంగళ్యలీల సొంపగు జవరాలు, మాంగళ్యలీల సొంపగు జవరాలు. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ. పలుకుల తేనియలోలుక, పలుకుల తేనియలోలుక, చెంత చిలుకలు కలకల పలుక. పలుకుల తేనియలోలుక, చెంత చిలుకలు కలకల పలుక. రవల గెలుపు పావలు ముద్దుగులుక, మీటి కలికి చూపుల మొనలు తడుకని చిలుక. వచ్చెను అలమేలు మంగ, రవల గెలుపు పావలు ముద్దుగులుక, మీటి కలికి చూపుల మొనలు తడుకని చిలుక. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ. రంభాది సతులెల్ల చేరి, రంభాది సతులెల్ల చేరి, ఎదుట గంభీర గతులను మీరా. రంభాది సతులెల్ల చేరి, ఎదుట గంభీర గతులను మీరా. నటనారంభములను మేలు కోరి, నటనారంభములను మేలు కోరి, కోలువ అంభోజాక్షుడవు. నొయ్యారి అంభోజాక్షుడౌ వెంకటేశు నొయ్యారి వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగ. विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।